त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेवः। ॐ श्री परमात्मने नमः। अथ करन्यासः। ॐ श्रीमद्भगवद्गीता मालामन्त्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः। श्रीकृष्ण परमात्मा देवता अशोच्यानन्नो शोचस्त्वं प्रज्ञावादांस भाषसे इति बीजं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति शक्तिः। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुच इति कीलकम्। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इत्यङ्गुष्ठाभ्यां नमः। न चैनं क्लेदयन्त्यापो न शोषयति मारुत इति तर्जनीभ्यां नमः। अच्छेद्योऽयं दाह्योऽयं क्लेद्यो अशोष्येव च इति मध्यमाभ्यां नमः। नित्या सर्वगता स्थाणुरश्लोऽयं सनातन इति अनामिकाभ्यां नमः। पश्चिमे पार्थरूपाणि सत्सोऽत्सहस्रशः इति कनिष्ठिकाभ्यां नमः। नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति करतलकरपृष्ठाभ्यां नमः इति करन्यासः। अथ हृदयादिन्यासः। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इति हृदयाय नमः। न चैनं क्लेदयन्त्यापो न शोषयति मारुत इति शिरसे स्वाहा। अच्छेद्योऽयं दाह्योऽयम् अक्लेद्यो अशोष्येव च इति शिखायै वखट। नित्या सर्वगता स्थाणुरश्लोऽयं सनातन इति कवचाय हुम। पश्चिमे पार्थरूपाणि सत्सोऽत्सहस्रशः इति नेत्र्याय वखट। नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति अस्त्राय फट। श्रीकृष्ण प्रीत्यर्थे पाठे विनियोगः। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीं मम त्वाम् अनुसन्दधामि भगवद्गीते भगवद्वैष्णवीं। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णा प्रज्वालितो ज्ञानमयः प्रदीपः। प्रपन्नपारिजाताय तोत्रवेत्रैकपाणे ज्ञानमुद्राय कृष्णाय गीतामृतद्विहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्रावती कृपणवाहिनी कर्णेन वेलाकुलाय स्वत्थाम्बिकर्णघोरमकरादुर्यो दुर्योधनावर्तिनी सूत्रीणा खलु पाण्डवैर्नदी कैवर्तका केशवः। पाराशर्यवचा सरोजमबलं गीतार्थगन्धोत्कटं नानाख्यानकेसरं हरिकथा सम्बोधनावोदितम्। लोके सज्जन खट्कपदैरहरः पेपीयमानं मुदा भूयात् भारत पंकजं कलिमलप्रध्वंसिनः श्रेयसे। मूकं करोति वाचालं पंगुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। गीताशास्त्रमिदं पूर्णं जापठेत प्रयतापमान् विष्णोः पदं वाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्भस्य स्नानं संसारमलनाशनं। गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिःसृता। भारतामृत सर्वस्वं विष्णुभक्तात् निश्चितं
गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सासुधीर्भोक्ता दुग्धं गीतामृतं महत्। एकं शास्त्रं देवकी पुत्र गीतमेको देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवाथ ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्त्यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुषुरासुरगणाः देवाय तस्मै नमः। अथ प्रथमोत्सवः श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। धृतराष्ट्रउवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवाश्चैव किं कुर्वत संजय दृष्ट्वा तु पाण्डवानीकम्। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनं ब्रवीत पश्यैतां पाण्डुपुत्राणाम् आचार्यमहती चमूं व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युधानो विराटस्य द्रुपदस्य महारथः धृष्टकेतुश्चेकितानाथ काशीराजस्य वीर्यवान् पुरजित्कुन्तीभोजस्य सभ्यस्य नरपुङ्गवः युधामन्यस्य विक्रान्त उत्तमौजास्य वीर्यवान् सौभद्रो द्रौपदेयास्य सर्वे एव महारथाः अस्माकं तु विशिष्टाये तानि बोध द्विजोत्तमनायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मस्य कर्णस्य कृपस्य कृशमितिञ्जय अश्वत्थामा विकर्णस्य सोमदत्तस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्वमेतेषां बलं भीमाभिरक्षितम् अयनेषु सर्वेषु यथाघा भागं व्यवस्थिता भीष्मेवाभिरक्षन्तु भवन्तः सर्वे एव हि तस्य संजयन् हर्षं कुरुवृद्ध पितामहः सिंहनादं विनदोच्चैः शङ्खं दद्मो प्रतापवान् तथा शङ्खास्य भैर्यस्य प्रणवानग्गो मुखः सा शैवाभ्यानन्तः स शब्दस्तुमुलोऽभवत् तथा श्वेतैर्हैर्युक्ते महत्स्यन्दने स्थितौ माधवा पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदद्मतो पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जया पौण्ड्रं दद्मो महाशङ्खं भीमकर्मा वृकोदरा अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरा नकुला सहदेवस्य सुघोषमणिपुष्पकौ काश्यस्य परमेश्वासा शिखण्डी च महारथा धृष्टद्युम्नो विराटस्य सात्विकेशा पराजिता द्रुपदो द्रौपदेयास सर्वसा पृथ्वीपते सौभद्रस्य महाबाहो शङ्खान् दद्मो पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यधारयत नमस्य पृथ्वीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजा प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवाः ऋषिकेशं तदा वाक्यम् इदमामहीपते अर्जुनोवाच सेनयोरुभयोर्मध्ये रथं स्थापयामि अच्युत यावदेतानि निरीक्षे अहं योद्धुकामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् वेक्षे अहं ययेते यत्र समागता धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापित्वा रथोत्तमं
भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् पश्ये समवेतान् कुरुनिति तत्र पश्यति सितान् पार्थ पितॄन् पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीस्तथा स्वसुरान् सुहृदस्यैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धून् वस्थितान् कृपया पर्याविष्टो विसीदन्नेदं ब्रवीत अर्जुन उवाच दृष्टेवं स्वजनं कृष्णायुत्सं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति बेपथुश्च शरीरे मे रोमहर्षस्य जायते गाण्डीवं स्रंसते हस्तात् त्यक्त्यक्त्यक्त्यक्त्यैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नु राज्येन गोविन्द किं भोगजीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च ता इमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्या पितरा पौत्रपुत्राः तथैव च पितामहा मातुला श्वशुरा पौत्रा श्याला सम्बन्धिनीस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य धार्तराष्ट्रान् का प्रीते स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यपि न पश्यन्ते लोभोपहत चेतसा कुलक्षये कृतं दोषं मित्रद्रोहे च पातकम् कथं न गेयमस्माभिः पापादस्मान् वर्तितुं कुलक्षये कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ते कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृतस्नम् अधर्मो अभिभवत्युत अधर्माभिभवात् कृष्णा प्रदुष्यन्ते कुलस्त्रिया स्त्रीषु दुष्टासु वार्ष्णेया जायते वर्णसङ्करा शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदक्रियाः दोषैरेते कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्मा कुलधर्मा शाश्वता उत्सन्नकुलधर्माणां मनुष्याणां जनार्दना नरके नियतं वासो भवतीत्यनुशुश्रुमा अहोवत् महत्पापं कर्तुं व्यवसिता वयं यद् राज्यसुखलोभेन हन्तुं स्वजनमुद्धताः यदि मामा प्रतीकारं वशस्त्रं शस्त्रपाणया धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् और संजय उवाच एवं मुक्त्वार्जुना संख्ये रथोपस्थ उपाविशत विसृज्य सासरं चापं शोकसंविघ्नमानसा ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुन विषाद योगो नाम प्रथमोत्सवः श्रीकृष्णार्पणमस्तु। अथ ओं श्री परमात्मने नमः। अथ द्वादशोत्सवः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सतति युक्ता ये भक्ता स्वां परिपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्री भगवान उवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्योपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गं चिन्त्यं च कूटस्थमचलं ध्रुवम् सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखदेहवद्भिर्वाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येनैव योगेन मां ध्यायन्तुपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात्।
भवामि नाचिरात् पार्थ मय्यावेशितचेतसां मयैर्मनया धत्स्व मयं बुद्धिं निवेशय निवसिष्य च मयैव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैदप्यशक्तोऽसि कर्तुं मद्योगमाश्रिता सर्वकर्म फलत्यागं तथा कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानमविशिष्यते ध्यानात् कर्मफलत्यागस्त्यागाक्षान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुणयैव च निर्ममो निरहङ्कारः समदुःखः सुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चया मय्यर्पितमनो बुद्धिर्यो मद्भक्तः समे प्रियः यस्मान्नो द्विजते लोको लोकानो द्विजते च या हर्षामर्षभयोद्योगैर्मुक्तो यः स च मे प्रियः अनपेक्षस्तु चिरदक्ष उदासीनो गतव्यथः सर्वारम्भ परित्यागी यो मद्भक्तः समे प्रियः यो न हृष्यति न द्वेषी न शोचति न काङ्क्षति शुभाशु परित्यागी भक्तिमान्यः समे प्रियः समाशत्रौ च मित्रे च तथा मानापमानयो शीतोष्ण सुखदुःखेषु समसङ्गविवर्जिता तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेत स्थिरमतिर्भक्तिमान् मे प्रियो नरः जेतु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेति यो मे प्रियः ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः। ओं श्रीकृष्णार्पणमस्तु। ओं श्री परमात्मने नमः। ओं श्रीमद्भगवद्गीता अथ एकादशोऽध्यायः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंगीतं यत्योक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्यभूतानां श्रुतो विस्तरसो मया त्वत्ताकमलपत्राक्ष महात्म्यमपि चावयम् एवमेतद्यथाथ त्वं त आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तमम् मनसे यदि तच्छक्यं मया दृष्टोमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्री भगवान् उवाच पश्य मे पार्थरूपाणि सत्सवत्शास्त्रसा नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनो मरुतस्तथा बहून् दृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत्कृतस्नं पश्याद सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव सुचक्षुषा दिव्यं ददामि ते चक्षु पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरि दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विशतोमुखम् दिवि सूर्यसहस्रस्य भवेदुगपदुत्थिताः यदि भासदृशी स्याद्भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृतस्नं प्राविभक्तमनेकधा अपश्यत् देवस्य शरीरे पाण्डवस्तदा तथा सा विस्मयाभीष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवास्तव देवदेहे सर्वस्तथा भूतविशेषसङ्घान् ब्रह्माण्डमीशं कमलासनस्थं ऋषिश सर्वानुरगांस दिव्यान् नानेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्यमन्तम् पश्यामि त्वां दोनिरीक्षं समन्तात् दीप्त्वा नलार्कद्युतिमप्रमेयम्
त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वं दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशस्य सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घा विशन्ति केचिद्भीता प्राज्वलयो गृह्णन्ति स्वस्तीति महर्षिसङ्घा स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसोजे च साध्या विश्वेयसिनो मरुतश्चोष्मपाश्च गन्धर्व यक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहो रूपादं बहुधरं बहुदृष्ट्वा करालं दृष्ट्वा लोका प्रव्यथितस्तथाहं नभास्पृशं दीप्तवनेकवर्णं व्याप्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्राव्यथितान्तरात्मा धृतिं न विन्द्यामि समं च विष्णो दृष्ट्वा करालानि च ते मुखानि दृश्यैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणसूतपुत्रस्तथासौ साहस्मदीयैरप्योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दृष्ट्वा करालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सदृश्यन्ते चूणितैरुत्तमाङ्गैः यथा नदीनां बाहो अम्बुवेगा समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिज्वलन्ति यथा प्रदीप्तं ज्वलनं पतंगा विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशन्ति लोका तवापि वक्त्राणि समृद्धवेगाः लेलीहसे ग्रसमाना समन्तात् लोकान् समग्रान् बदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत् समग्रं भासस्तवोग्रा प्रतपन्ति विष्णु आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्ता ऋतेऽपि त्वां न भविष्यन्ति सर्वे जे अवस्थिता प्रत्ययनीकेषु जोधाः तस्मादुत्तिष्ठ यशो लभस्य जित्वा शत्रून् भुक्ष राज्यं समृद्धं मयैवैते निहिता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतास्त्वं जयिमा व्यथिष्ठा युद्धस्य जेतासि रणे सपत्नान् संजय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमाना किरीटी नमस्कृत्वा भूयेवाह कृष्णं सकद्गदं भीता प्रणम्य अर्जुनुवाच स्थाने ऋषिकेश प्रकीर्त्या जगत्प्रहस्य तनुरज्यते च रक्षांसि भीतान् दिशो द्रवन्ति सर्वे नमस्यञ्च सिद्धसङ्घाः कस्मास्तेनाग्नमेरन् महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवे जगन्निवास त्वमक्षरं सदसतत्परं यत् त्वमादिदेव पुरुषः पुराणा त्वमस्य विश्वस्य परं निधानं वेतासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वयनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोस्ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति यजानता महिमानं तवेदं मयात् प्रमादात् प्रणवेन वापि यच्चावः सार्थं सत्कृतोऽसि विहारशय्यासन भोजनेषु एको अथवाप्यच्युत तत्समक्षं तच्छामये त्वामहमप्रमेयम्
पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समोऽस्त्यभ्यधिका कुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामीशमीड्यं पितेव पुत्रस्य सखेव सख्यु प्रिया प्रियार्हसि देव सोढुम् अदृष्टपूर्वं हृष्टोऽस्मि दृष्ट्वा भयेन चाप्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्त इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्री भगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगा तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञाधैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपा शक्यहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीदृङ्गमेदं व्यपेतभिः प्रीतमना पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयाश्वासयामास भीतमेनं भूत्वा पुनः सौम्य बपुर्महात्मा। अर्जुन उवाच दृष्टेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः। श्री भगवान् उवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन चेज्या शक्य एवं विधो दृष्टवानसि मा यथा भक्त्या त्वनन्या शक्यहमेवं विधो अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत् परमो मद्भक्त संगवर्जिता निर्वैरा सर्वभूतेषु यासा मामेति पांडव। ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप दर्शन योगो नाम एकादशोऽध्यायः। श्रीकृष्णार्पणमस्तु। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव सर्व